अथ श्री एकमुखी हनुमत्कवचम्। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमते नमः। एकदा सुखमासीनं शङ्करं लोकशङ्करं पप्रच्छ गिरिजाकान्तं कर्पूरधवलं शिवं। पार्वत्युवाच भगवन् देवदेवेश लोकनाथ जगद्गुरो शोकाकुलानां लोकानां केन रक्षा भवेद्ध्रुवं। संग्रामे संकटे घोरे भूतप्रेतादिके भये दुःखदावाग्निसन्तप्त चेतसां दुःखभागिनाम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि लोकानां हितकाम्यया विभीषणाय रामेण प्रेम्णा दत्तं च यत्पुरा। कवचं कपिनाथस्य वायुपुत्रस्य धीमतः गुह्यं ते सम्प्रवक्ष्यामि विशेषात् शृणु सुन्दरी। ॐ अस्य श्रीहनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप्छन्दः श्रीमहावीरो हनुमान् देवता मारुतात्मज इति बीजम्। ॐ अञ्जनासूनुरिति शक्तिः। ॐ ह्रैं ह्रां ह्रौं इति कवचम्। स्वाहा इति कीलकम्। लक्ष्मणप्राणदाता इति बीजम्। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। अथ न्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासूनवे हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुसुतात्मने शिखायै वसट्। ॐ वज्रदेहाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ ब्रह्मास्त्रनिवारणाय अस्त्राय फट्। ॐ रामदूताय विद्महे कपिराजाय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ हुं फट् स्वाहा इति दिग्बन्धः। अथ ध्यानम्। ॐ ध्यायेद्बालदिवाकरधृतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं मौञ्जीययज्ञोपवीतारुणरुचिरशिखाशोभितं कुण्डलाङ्गं भक्तानामिष्टदं तं प्रणतमुनिजनं वेदनादप्रमोदम् ध्यायेद्देवं विधेवं प्लवगकुलपतिं गोष्पदीभूतवार्धिं वज्राङ्गं पिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्धकर्मकुशलं पारावारपराक्रमं वामहस्ते महावृक्षं दशास्यकरखण्डनम् उद्यद्दक्षिणदोरदण्डं हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिद्विभुजं च कृताञ्जलिं कुण्डलद्वयसंसोऽभिमुखाम्भोजं हरिं भजेत्। उद्यदादित्यसङ्कासमुदारभुजविक्रमम्। कन्दर्पकोटिलावण्यं सर्वविद्याविशारदम्। श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम्। अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। अपराजित नमस्तेस्तु नमस्ते रामपूजित। प्रस्थानं च करिष्यामि सिद्धिर्भवतु मे सदा। यो वारान्निधिमल्पपल्लवमिवोल्लङ्घ्य प्रतापान्वितो वैदेही घनशोकतापहरणे वैकुण्ठतत्त्वप्रियः। अच्छाद्यर्चितराक्षसेश्वरमहादर्पापहारीरणे सोऽयं वानरपुङ्गवोऽवतु सदा युष्मान् समीरात्मजः। वज्राङ्गं पिङ्गकेशं कनकमयलसत्कुण्डलाक्रान्तगण्डं नानाविद्याधिनाथं करतलविधृतं पूर्णकुम्भं दृढं च भक्ताभीष्टाधिकारं विदधति च सदा सर्वदा सुप्रसन्नम्। त्रैलोक्यत्राणकारं सकलभुवनगं रामदूतं नमामि। उद्यल्लाङ्गूलकेशप्रलयजलधरं भीममूर्तिं कपीन्द्रं वन्दे रामाङ्घ्रिपद्मभ्रमरपरिवृतं तत्त्वसारं प्रसन्नम्। वज्राङ्गं वज्ररूपं कनकमयलसत्कुण्डलाक्रान्तगण्डं दम्भोलिस्तम्भसारप्रहरणविकटं भूतरक्षोधिनाथं वामे करे वैरिभयं वहन्तं शैलं च दक्षे निजकण्ठलग्नं दधानमासाद्य सुवर्णवर्णं भजे ज्वलत्कुण्डलरामदूतम्। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमण्डलं दिव्यगेहकदलीवनान्तरे भावयामि पवमाननन्दनम्। ईश्वर उवाच। इति वदति विशेषाद्राघवो राक्षसेन्द्रं प्रमुदितवरचित्तो रावणस्यानुजोह रघुवरवरदूतं पूजयामास भूयः। स्तुतिभिरकृतार्थः स्वं परं मन्यमानः। वन्दे विद्युद्वलयसुभगस्वर्णयज्ञोपवीतं कर्णद्वन्द्वे कनकरुचिरे कुण्डले धारयन्तम्। उच्चैर्हस्यद्युमणिकिरणश्रेणिसम्भाविताङ्गं शत्कौपीनं कपिवरवृतं कामरूपं कपीन्द्रं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं सततं स्मरामि। ॐ नमो भगवते हृदयाय नमः। ॐ आञ्जनेयाय शिरसे स्वाहा। ॐ रुद्रमूर्तये शिखायै वषट्। ॐ रामदूताय कवचाय हुं। ॐ हनुमते नेत्रत्रयाय वौषट्। ॐ अग्निगर्भाय अस्त्राय फट्। ॐ नमो भगवते अङ्गुष्ठाभ्यां नमः। ॐ आञ्जनेयाय तर्जनीभ्यां नमः। ॐ रुद्रमूर्तये मध्यमाभ्यां नमः। ॐ वायुसूनवे अनामिकाभ्यां नमः। ॐ हनुमते कनिष्ठिकाभ्यां नमः। ॐ अग्निगर्भाय करतलकरपृष्ठाभ्यां नमः। अथ मन्त्र उच्यते। ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः। ॐ ह्रीं ह्रौं ॐ नमो भगवते महाबलपराक्रमाय भूतप्रेतपिशाच शाकिनी डाकिनी यक्षिणी पूतनामारी महामारी भैरव यक्ष वेताल राक्षस ग्रह राक्षसादिकं क्षणेन हन हन भञ्जय भञ्जय मारय मारय शिक्षय शिक्षय। महामाहेश्वर रुद्रावतार हुं फट् स्वाहा। ॐ नमो भगवते हनुमदाख्याय रुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु ह्रां ह्रीं ह्रूं ठं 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 फट् स्वाहा। ॐ नमो भगवते अञ्जनीगर्भसम्भूताय रामलक्ष्मणानन्दकराय कपिशैन्यप्रकाशनाय पर्वतोत्पाटनाय सुग्रीवसाधकाय रणोच्चाटनाय कुमारब्रह्मचारिणे गम्भीरशब्दोदयाय ॐ ह्रां ह्रीं ह्रूं सर्वदुष्टनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्रहानुभूतभविष्यवर्तमानान् दूरस्थान् समीपस्थान् सर्वकालदुष्टदुर्बुद्धीनुच्चाटयोच्चाटय परबलानि क्षोभय क्षोभय मम सर्वकार्यं साधय साधय हनुमते। ॐ ह्रां ह्रीं ह्रूं फट् देहि। ॐ शिवं सिद्धं ह्रां ह्रीं ह्रूं ह्रौं स्वाहा। ॐ नमो हनुमते परकृतान् तन्त्रमन्त्रपराहङ्कारभूतप्रेतपिशाच परदृष्टि सर्वविघ्न दुर्जन चेटकविधान् सर्वग्रहान् निवारय निवारय वध वध पच पच दल दल किल किल सर्वकुयन्त्राणि दुष्टवाचं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकनी डाकनीनां विषं दुष्टानां सर्वविषयान् आकर्षय आकर्षय मर्दय मर्दय भेदय भेदय मृत्यु मृत्पाटयोत्पाटय शोषय शोषय ज्वल ज्वल प्रज्वल प्रज्वल भूतमण्डलं प्रेतमण्डलं पिशाचमण्डलं निराशय निराशय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विषमज्वर माहेश्वरज्वरान् छिन्धि छिन्धि भिन्धि भिन्धि अक्षिशूल वक्षःशूल सरोभ्यन्तरशूल गुल्मशूल पित्तशूल ब्रह्मराक्षसकुल परकुल नागकुल विषं नाशय नाशय निर्विषं कुरु कुरु फट् स्वाहा। ॐ ह्रीं सर्वदुष्टग्रहान् निवारय फट् स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानरमुखाय हन हन पापदृष्टिं षण्ढदृष्टिं हन हन हनुमदाज्ञया स्फुर स्फुर फट् स्वाहा। श्रीराम उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः प्रतीच्यां पातु रक्षोघ्नम् उत्तरस्यामब्धिपारगः उदीच्यामूर्ध्वगः पातु केसरी प्रियनन्दनः अधश्च विष्णुभक्तस्तु पातु मध्ये च पावनिः आवान्तरदिशः पातु सीताशोकविनाशनः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः बालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारी च पातु नः प्लगवेश्वरः कपोलकर्णमूले तु पातु श्रीरामकिङ्करः नासाग्रे अञ्जनासोनुर्वक्त्रं पातु हरीश्वरः वाचं रुद्रप्रियः पातु जिह्वां पिङ्गललोचनः पातु दन्तान् फाल्गुनेष्टश्चिबुकं दैत्यप्राणहृत् पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः भुजौ पातु महातेजाः करौ तु चरणायुधः नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः। लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरम्। नाभिं च रामदूतस्तु कटिं पात्वनिलात्मजः। गुह्यं पातु महाप्राज्ञः सृक्किणी च शिवप्रियः। ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः। जङ्घे पातु महाबाहुर्गुल्फौ पातु महाबलः। अचलोद्धारकः पातु पादौ भास्करसन्निभः। पादान्ते सर्वसत्त्वाढ्यः पातु पादाङ्गुलिस्तथा। सर्वाङ्गानि महावीरः पातु रोमाणि चात्मवान्। हनुमत्कवचं यस्तु पठेद् विद्वान् विचाक्षणः। स एव पुरुषश्रेष्ठो भक्तिं मुक्तिं च विन्दति। त्रिकालमेककालं वा पठेन्मासत्रयं सदा। सर्वान् रिपून् क्षणे जित्वा स पुमान् श्रियमापुनीयात्। मध्यरात्रे जले स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादितापत्रयनिवारणम्। आर्किवारे स्वत्थमूले स्थित्वा पठति यः पुमान्। अचलां श्रियमाप्नोति सङ्ग्रामे विजयी भवेत्। यः करे धारयेन्नित्यं स पुमान् श्रियमापुनीयात्। विवाहे दिव्यकाले च द्यूते राजकुले रणे। भूतप्रेतमहादुर्गे रणे सागरसम्प्लवे। दशवारं पठेद्रात्रौ मिताहारी जितेन्द्रियः। विजयं लभते लोके मानवेषु नराधिपः। सिंहव्याघ्रभये चाग्नौ सरशस्त्रास्त्रयातने। शृङ्खलाबन्धने चैव कारागृहनियन्त्रणे। कायस्तम्भने वह्निदाहे गात्ररोगे च दारुणे। शोके महारणे चैव ब्रह्मग्रहविनाशने। सर्वदा तु पठेन्नित्यं जयमाप्नोत्यसंशयम्। भूर्जे वा वसने रक्ते क्षौमे वा तालपत्रके। त्रिगन्धेनाथवामस्य लिखित्वा धारयेन्नरः। पञ्चसप्तत्रिलोहैर्वा गोपितं कवचं शुभम्। गले कट्यां बाहुमूले वा कण्ठे शिरसि धारितम्। सर्वान् कामानवाप्नोति सत्यं श्रीरामभाषितम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः। आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। ॐ हनुमानञ्जनाशोनुर्वायुपुत्रो महाबलः। श्रीरामेष्टः फाल्गुनसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनधान्यं भवेत् तस्य दुःखं नैव कदाचन। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमते नमः। एकदा सुखमासीनं शङ्करं लोकशङ्करं। पप्रच्छ गिरिजाकान्तं कर्पूरधवलं शिवं। पार्वत्युवाच भगवन् देवदेवेश लोकनाथ जगद्गुरो। शोकाकुलानां लोकानां केन रक्षा भवेद्ध्रुवम्। संग्रामे संकटे घोरे भूतप्रेतादिके भये। दुःखदावाग्निसन्तप्त चेतसां दुःखभागिनाम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि लोकानां हितकाम्यया। विभीषणाय रामेण प्रेम्णा दत्तं च यत्पुरा। कवचं कपिनाथस्य वायुपुत्रस्य धीमतः। गुह्यं ते सम्प्रवक्ष्यामि विशेषात् शृणु सुन्दरी। ॐ अस्य श्रीहनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्रीमहावीरो हनुमान् देवता, मारुतात्मज इति बीजम्। ॐ अञ्जनासूनुरिति शक्तिः। ॐ ह्रैं ह्रां ह्रौं इति कवचम्। स्वाहा इति कीलकम्। लक्ष्मणप्राणदाता इति बीजम्। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। अथ न्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासूनवे हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुसुतात्मने शिखायै वसट्। ॐ वज्रदेहाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ ब्रह्मास्त्रनिवारणाय अस्त्राय फट्। ॐ रामदूताय विद्महे कपिराजाय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ हुं फट् स्वाहा इति दिग्बन्धः। अथ ध्यानम्। ॐ ध्यायेद्बालदिवाकरधृतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं मौञ्जीययज्ञोपवीतारुणरुचिरशिखाशोभितं कुण्डलाङ्गं भक्तानामिष्टदं तं प्रणतमुनिजनं वेदनादप्रमोदं ध्यायेद्देवं विधेवं प्लवगकुलपतिं गोष्पदीभूतवार्धिं वज्राङ्गं पिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्धकर्मकुशलं पारावारपराक्रमं वामहस्ते महावृक्षं दशास्यकरखण्डनम् उद्यद्दक्षिणदोरदण्डं हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिद्विभुजं च कृताञ्जलिं कुण्डलद्वयसंसोऽभिमुखाम्भोजं हरिं भजेत्। उद्यदादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। अपराजितनमस्तेस्तु नमस्ते रामपूजित। प्रस्थानं च करिष्यामि सिद्धिर्भवतु मे सदा। यो वारान्निधिमल्पपल्लवमिवोल्लङ्घ्य प्रतापान्वितो वैदेही घनशोकतापहरणे वैकुण्ठतत्त्वप्रियः। अच्छाद्यर्चितराक्षसेश्वरमहादर्पापहारीरणे सोऽयं वानरपुङ्गवोऽवतु सदा युष्मान् समीरात्मजः। वज्राङ्गं पिङ्गकेशं कनकमयलसत्कुण्डलाक्रान्तगण्डं नानाविद्याधिनाथं करतलविधृतं पूर्णकुम्भं दृढं च भक्ताभीष्टाधिकारं विदधति च सदा सर्वदा सुप्रसन्नं। त्रैलोक्यत्राणकारं सकलभुवनगं रामदूतं नमामि। उद्यल्लाङ्गूलकेशप्रलयजलधरं भीममूर्तिं कपीन्द्रं वन्दे रामाङ्घ्रिपद्मभ्रमरपरिवृतं तत्त्वसारं प्रसन्नं। वज्राङ्गं वज्ररूपं कनकमयलसत्कुण्डलाक्रान्तगण्डं दम्भोलिस्तम्भसारप्रहरणविकटं भूतरक्षोधिनाथं वामे करे वैरिभयं वहन्तं शैलं च दक्षे निजकण्ठलग्नं दधानमासाद्य सुवर्णवर्णं भजे ज्वलत्कुण्डलरामदूतम्। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमण्डलं दिव्यगेहकदलीवनान्तरे भावयामि पवमाननन्दनम्। ईश्वर उवाच। इति वदति विशेषाद्राघवो राक्षसेन्द्रं प्रमुदितवरचित्तो रावणस्यानुजोह रघुवरवरदूतं पूजयामास भूयः। स्तुतिभिरकृतार्थः स्वं परं मन्यमानः। वन्दे विद्युद्वलयसुभगस्वर्णयज्ञोपवीतं कर्णद्वन्द्वे कनकरुचिरे कुण्डले धारयन्तम् उच्चैर्हस्यद्युमणिकिरणश्रेणिसम्भाविताङ्गं शत्कौपीनं कपिवरवृतं कामरूपं कपीन्द्रं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं सततं स्मरामि। ॐ नमो भगवते हृदयाय नमः। ॐ आञ्जनेयाय शिरसे स्वाहा। ॐ रुद्रमूर्तये शिखायै वषट्। ॐ रामदूताय कवचाय हुं। ॐ हनुमते नेत्रत्रयाय वौषट्। ॐ अग्निगर्भाय अस्त्राय फट्। ॐ नमो भगवते अङ्गुष्ठाभ्यां नमः। ॐ आञ्जनेयाय तर्जनीभ्यां नमः। ॐ रुद्रमूर्तये मध्यमाभ्यां नमः। ॐ वायुसूनवे अनामिकाभ्यां नमः। ॐ हनुमते कनिष्ठिकाभ्यां नमः। ॐ अग्निगर्भाय करतलकरपृष्ठाभ्यां नमः। अथ मन्त्र उच्यते। ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः। ॐ ह्रीं ह्रौं ॐ नमो भगवते महाबलपराक्रमाय भूतप्रेतपिशाच शाकिनी डाकिनी यक्षिणी पूतनामारी महामारी भैरव यक्ष वेताल राक्षस ग्रह राक्षसादिकं क्षणेन हन हन भञ्जय भञ्जय मारय मारय शिक्षय शिक्षय महामाहेश्वर रुद्रावतार हुं फट् स्वाहा। ॐ नमो भगवते हनुमदाख्याय रुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु ह्रां ह्रीं ह्रूं ठं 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 फट् स्वाहा। ॐ नमो भगवते अञ्जनीगर्भसम्भूताय रामलक्ष्मणानन्दकराय कपिशैन्यप्रकाशनाय पर्वतोत्पाटनाय सुग्रीवसाधकाय रणोच्चाटनाय कुमारब्रह्मचारिणे गम्भीरशब्दोदयाय ॐ ह्रां ह्रीं ह्रूं सर्वदुष्टनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्रहानुभूतभविष्यवर्तमानान् दूरस्थान् समीपस्थान् सर्वकालदुष्टदुर्बुद्धीनुच्चाटयोच्चाटय परबलानि क्षोभय क्षोभय मम सर्वकार्यं साधय साधय हनुमते। ॐ ह्रां ह्रीं ह्रूं फट् देहि। ॐ शिवं सिद्धं ह्रां ह्रीं ह्रूं ह्रौं स्वाहा। ॐ नमो हनुमते परकृतान्तन्त्रमन्त्रपराहङ्कारभूतप्रेतपिशाच परदृष्टि सर्वविघ्न दुर्जन चेटक विधान सर्वग्रहान् निवारय निवारय। वध वध पच पच दल दल किल किल सर्वकुयन्त्राणि दुष्टवाचं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकनी डाकनीनां विषं दुष्टानां सर्वविषयान् आकर्षय आकर्षय मर्दय मर्दय भेदय भेदय मृत्यु मृत्पाटयोत्पाटय शोषय शोषय ज्वल ज्वल प्रज्वल प्रज्वल भूतमण्डलं प्रेतमण्डलं पिशाचमण्डलं निराशय निराशय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विषमज्वर माहेश्वरज्वरान् छिन्धि छिन्धि भिन्धि भिन्धि अक्षिशूल वक्षःशूल सरोभ्यन्तरशूल गुल्मशूल पित्तशूल ब्रह्मराक्षसकुल परकुल नागकुल विषं नाशय नाशय निर्विषं कुरु कुरु फट् स्वाहा। ॐ ह्रीं सर्वदुष्टग्रहान् निवारय फट् स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानरमुखाय हन हन पापदृष्टिं षण्ढदृष्टिं हन हन हनुमदाज्ञया स्फुर स्फुर फट् स्वाहा। श्रीराम उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः प्रतीच्यां पातु रक्षोघ्नम् उत्तरस्यामब्धिपारगः उदीच्यामूर्ध्वगः पातु केसरी प्रियनन्दनः अधश्च विष्णुभक्तस्तु पातु मध्ये च पावनिः आवान्तरदिशः पातु सीताशोकविनाशनः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः बालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारी च पातु नः प्लगवेश्वरः कपोलकर्णमूले तु पातु श्रीरामकिङ्करः नासाग्रे अञ्जनासोनुर्वक्त्रं पातु हरीश्वरः वाचं रुद्रप्रियः पातु जिह्वां पिङ्गललोचनः पातु दन्तान् फाल्गुनेष्टश्चिबुकं दैत्यप्राणहृत् पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः भुजौ पातु महातेजाः करौ तु चरणायुधः नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरं नाभिं च रामदूतस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञः सृक्किणी च शिवप्रियः ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः जङ्घे पातु महाबाहुर्गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः पादान्ते सर्वसत्त्वाढ्यः पातु पादाङ्गुलिस्तथा सर्वाङ्गानि महावीरः पातु रोमाणि चात्मवान् हनुमत्कवचं यस्तु पठेद् विद्वान् विचाक्षणः स एव पुरुषश्रेष्ठो भक्तिं मुक्तिं च विन्दति त्रिकालमेककालं वा पठेन्मासत्रयं सदा सर्वान् रिपून् क्षणे जित्वा स पुमान् श्रियमापुनीयात् मध्यरात्रे जले स्थित्वा सप्तवारं पठेद्यदि क्षयापस्मारकुष्ठादितापत्रयनिवारणम् आर्किवारे स्वत्थमूले स्थित्वा पठति यः पुमान् अचलां श्रियमाप्नोति सङ्ग्रामे विजयी भवेत् यः करे धारयेन्नित्यं स पुमान् श्रियमापुनीयात्। विवाहे दिव्यकाले च द्यूते राजकुले रणे भूतप्रेतमहादुर्गे रणे सागरसम्प्लवे। दशवारं पठेद्रात्रौ मिताहारी जितेन्द्रियः विजयं लभते लोके मानवेषु नराधिपः। सिंहव्याघ्रभये चाग्नौ सरशस्त्रास्त्रयातने शृङ्खलाबन्धने चैव कारागृहनियन्त्रणे कायस्तम्भने वह्निदाहे गात्ररोगे च दारुणे शोके महारणे चैव ब्रह्मग्रहविनाशने सर्वदा तु पठेन्नित्यं जयमाप्नोत्यसंशयम्। भूर्जे वा वसने रक्ते क्षौमे वा तालपत्रके त्रिगन्धेनाथ वामस्य लिखित्वा धारयेन्नरः। पञ्चसप्तत्रिलोहैर्वा गोपितं कवचं शुभं गले कट्यां बाहुमूले वा कण्ठे शिरसि धारितं सर्वान् कामान् वाप्नोति सत्यं श्रीरामभाषितम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। ॐ हनुमानञ्जनाशोनुर्वायुपुत्रो महाबलः श्रीरामेष्टः फाल्गुनसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनधान्यं भवेत् तस्य दुःखं नैव कदाचन। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमते नमः। एकदा सुखमासीनं शङ्करं लोकशङ्करं पप्रच्छ गिरिजाकान्तं कर्पूरधवलं शिवं। पार्वत्युवाच भगवन् देवदेवेश लोकनाथ जगद्गुरो शोकाकुलानां लोकानां केन रक्षा भवेद्ध्रुवं। संग्रामे संकटे घोरे भूतप्रेतादिके भये दुःखदावाग्निसन्तप्त चेतसां दुःखभागिनाम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि लोकानां हितकाम्यया विभीषणाय रामेण प्रेम्णा दत्तं च यत्पुरा। कवचं कपिनाथस्य वायुपुत्रस्य धीमतः गुह्यं ते सम्प्रवक्ष्यामि विशेषात् शृणु सुन्दरी। ॐ अस्य श्रीहनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप्छन्दः श्रीमहावीरो हनुमान् देवता मारुतात्मज इति बीजम्। ॐ अञ्जनासूनुरिति शक्तिः। ॐ ह्रैं ह्रां ह्रौं इति कवचम्। स्वाहा इति कीलकम्। लक्ष्मणप्राणदाता इति बीजम्। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। अथ न्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासूनवे हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुसुतात्मने शिखायै वसट्। ॐ वज्रदेहाय कवचाय हुम्। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ ब्रह्मास्त्रनिवारणाय अस्त्राय फट्। ॐ रामदूताय विद्महे कपिराजाय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ हुं फट् स्वाहा इति दिग्बन्धः। अथ ध्यानम्। ॐ ध्यायेद्बालदिवाकरधृतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं मौञ्जीययज्ञोपवीतारुणरुचिरशिखाशोभितं कुण्डलाङ्गं भक्तानामिष्टदं तं प्रणतमुनिजनं वेदनादप्रमोदं ध्यायेद्देवं विधेवं प्लवगकुलपतिं गोष्पदीभूतवार्धिं वज्राङ्गं पिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्धकर्मकुशलं पारावारपराक्रमं वामहस्ते महावृक्षं दशास्यकरखण्डनम् उद्यद्दक्षिणदोरदण्डं हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिद्विभुजं च कृताञ्जलिं कुण्डलद्वयसंशोभिमुखाम्भोजं हरिं भजेत्। उद्यदादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। अपराजितनमस्तेस्तु नमस्ते रामपूजित। प्रस्थानं च करिष्यामि सिद्धिर्भवतु मे सदा। यो वारान्निधिमल्पपल्लवमिवोल्लङ्घ्य प्रतापान्वितो वैदेही घनशोकतापहरणे वैकुण्ठतत्त्वप्रियः। अच्छाद्यर्चितराक्षसेश्वरमहादर्पापहारीरणे सोऽयं वानरपुङ्गवोऽवतु सदा युष्मान् समीरात्मजः। वज्राङ्गं पिङ्गकेशं कनकमयलसत्कुण्डलाक्रान्तगण्डं नानाविद्याधिनाथं करतलविधृतं पूर्णकुम्भं दृढं च भक्ताभीष्टाधिकारं विदधति च सदा सर्वदा सुप्रसन्नं। त्रैलोक्यत्राणकारं सकलभुवनगं रामदूतं नमामि। उद्यल्लाङ्गूलकेशप्रलयजलधरं भीममूर्तिं कपीन्द्रं वन्दे रामाङ्घ्रिपद्मभ्रमरपरिवृतं तत्त्वसारं प्रसन्नं। वज्राङ्गं वज्ररूपं कनकमयलसत्कुण्डलाक्रान्तगण्डं दम्भोलिस्तम्भसारप्रहरणविकटं भूतरक्षोधिनाथं वामे करे वैरिभयं वहन्तं शैलं च दक्षे निजकण्ठलग्नं दधानमासाद्य सुवर्णवर्णं भजे ज्वलत्कुण्डलरामदूतं। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमण्डलं दिव्यगेहकदलीवनान्तरे भावयामि पवमाननन्दनम्। ईश्वर उवाच इति वदति विशेषाद्राघवो राक्षसेन्द्रं प्रमुदितवरचित्तो रावणस्यानुजोह रघुवरवरदूतं पूजयामास भूयः। स्तुतिभिरकृतार्थः स्वं परं मन्यमानः वन्दे विद्युद्वलयसुभगस्वर्णयज्ञोपवीतं। कर्णद्वन्द्वे कनकरुचिरे कुण्डले धारयन्तम् उच्चैर्हस्यद्युमणिकिरणश्रेणिसम्भाविताङ्गं षट्कौपीनं कपिवरवृतं कामरूपं कपीन्द्रं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं सततं स्मरामि। ॐ नमो भगवते हृदयाय नमः। ॐ आञ्जनेयाय शिरसे स्वाहा। ॐ रुद्रमूर्तये शिखायै वषट्। ॐ रामदूताय कवचाय हुं। ॐ हनुमते नेत्रत्रयाय वौषट्। ॐ अग्निगर्भाय अस्त्राय फट्। ॐ नमो भगवते अङ्गुष्ठाभ्यां नमः। ॐ आञ्जनेयाय तर्जनीभ्यां नमः। ॐ रुद्रमूर्तये मध्यमाभ्यां नमः। ॐ वायुसूनवे अनामिकाभ्यां नमः। ॐ हनुमते कनिष्ठिकाभ्यां नमः। ॐ अग्निगर्भाय करतलकरपृष्ठाभ्यां नमः। अथ मन्त्र उच्यते। ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः। ॐ ह्रीं ह्रौं ॐ नमो भगवते महाबलपराक्रमाय भूतप्रेत पिशाच शाकिनी डाकिनी यक्षिणी पूतना मारी महामारी भैरव यक्ष वेताल राक्षस ग्रह राक्षसादिकं क्षणेन हन हन भञ्जय भञ्जय मारय मारय शिक्षय शिक्षय महामाहेश्वर रुद्रावतार हुं फट् स्वाहा। ॐ नमो भगवते हनुमदाख्याय रुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु ह्रां ह्रीं ह्रूं ठं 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 फट् स्वाहा। ॐ नमो भगवते अञ्जनीगर्भसम्भूताय रामलक्ष्मणानन्दकराय कपिशैन्यप्रकाशनाय पर्वतोत्पाटनाय सुग्रीवसाधकाय रणोच्चाटनाय कुमारब्रह्मचारिणे गम्भीरशब्दोदयाय ॐ ह्रां ह्रीं ह्रूं सर्वदुष्टनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्रहानुभूतभविष्यवर्तमानान् दूरस्थान् समीपस्थान् सर्वकालदुष्टदुर्बुद्धीनुच्चाटयोच्चाटय परबलानि क्षोभय क्षोभय मम सर्वकार्यं साधय साधय हनुमते। ॐ ह्रां ह्रीं ह्रूं फट् देहि। ॐ शिवं सिद्धं ह्रां ह्रीं ह्रूं ह्रौं स्वाहा। ॐ नमो हनुमते परकृतान् तन्त्रमन्त्रपराहङ्कारभूतप्रेत पिशाच परदृष्टि सर्वविघ्न दुर्जन चेटक विधान् सर्वग्रहान् निवारय निवारय वध वध पच पच दल दल किल किल सर्वकुयन्त्राणि दुष्टवाचं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकनी डाकनीनां विषं दुष्टानां सर्वविषयान् आकर्षय आकर्षय मर्दय मर्दय भेदय भेदय मृत्यु मृत्पाटयोत्पाटय शोषय शोषय ज्वल ज्वल प्रज्वल प्रज्वल भूतमण्डलं प्रेतमण्डलं पिशाचमण्डलं निराशय निराशय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विषमज्वर माहेश्वरज्वरान् छिन्धि छिन्धि भिन्धि भिन्धि। अक्षिशूल वक्षःशूल सरोभ्यन्तरशूल गुल्मशूल पित्तशूल ब्रह्मराक्षसकुल परकुल नागकुल विषं नाशय नाशय निर्विषं कुरु कुरु फट् स्वाहा। ॐ ह्रीं सर्वदुष्टग्रहान् निवारय फट् स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानरमुखाय हन हन पापदृष्टिं षण्ढदृष्टिं हन हन हनुमदाज्ञया स्फुर स्फुर फट् स्वाहा। श्रीराम उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः प्रतीच्यां पातु रक्षोघ्नम् उत्तरस्यामब्धिपारगः उदीच्यामूर्ध्वगः पातु केसरी प्रियनन्दनः अधश्च विष्णुभक्तस्तु पातु मध्ये च पावनिः आवान्तरदिशः पातु सीताशोकविनाशनः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः बालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारे च पातु नः प्लगवेश्वरः कपोलकर्णमूले तु पातु श्रीरामकिङ्करः नासाग्रे अञ्जनासोनुर्वक्त्रं पातु हरीश्वरः वाचं रुद्रप्रियः पातु जिह्वां पिङ्गललोचनः पातु दन्तान् फाल्गुनेष्टश्चिबुकं दैत्यप्राणहृत् पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः भुजौ पातु महातेजाः करौ तु चरणायुधः नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरं नाभिं च रामदूतस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञः सृक्किणी च शिवप्रियः ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः जङ्घे पातु महाबाहुर्गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः पादान्ते सर्वसत्त्वाढ्यः पातु पादाङ्गुलिस्तथा सर्वाङ्गानि महावीरः पातु रोमाणि चात्मवान् हनुमत्कवचं यस्तु पठेद् विद्वान् विचाक्षणः स एव पुरुषश्रेष्ठो भक्तिं मुक्तिं च विन्दति त्रिकालमेककालं वा पठेन्मासत्रयं सदा सर्वान् रिपून् क्षणे जित्वा स पुमान् श्रियमापुनीयात् मध्यरात्रे जले स्थित्वा सप्तवारं पठेद्यदि क्षयापस्मारकुष्ठादितापत्रयनिवारणम् आर्किवारे स्वत्थमूले स्थित्वा पठति यः पुमान् अचलां श्रियमाप्नोति सङ्ग्रामे विजयी भवेत् यः करे धारयेन्नित्यं स पुमान् श्रियमापुनीयात् विवाहे दिव्यकाले च द्यूते राजकुले रणे भूतप्रेतमहादुर्गे रणे सागरसम्प्लवे दशवारं पठेद्रात्रौ मिताहारी जितेन्द्रियः विजयं लभते लोके मानवेषु नराधिपः सिंहव्याघ्रभये चाग्नौ सरशस्त्रास्त्रयातने शृङ्खलाबन्धने चैव कारागृहनियन्त्रणे कायस्तम्भने वह्निदाहे गात्ररोगे च दारुणे शोके महारणे चैव ब्रह्मग्रहविनाशने सर्वदा तु पठेन्नित्यं जयमाप्नोत्यसंशयम् भूर्जे वा वसने रक्ते क्षौमे वा तालपत्रके त्रिगन्धेनाथवामस्य लिखित्वा धारयेन्नरः पञ्चसप्तत्रिलोहैर्वा गोपितं कवचं शुभं गले कट्यां बाहुमूले वा कण्ठे शिरसि धारितम् सर्वान् कामानवाप्नोति सत्यं श्रीरामभाषितम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं। यः शोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। ॐ हनुमानञ्जनाशोनुर्वायुपुत्रो महाबलः श्रीरामेष्टः फाल्गुनसखः पिङ्गाक्षोमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशनः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः स्वापकाले प्रबोधे च यात्राकाले च यः पठेत् तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनधान्यं भवेत् तस्य दुःखं नैव कदाचन। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमते नमः। एकदा सुखमासीनं शङ्करं लोकशङ्करं पप्रक्ष गिरिजाकान्तं कर्पूरधवलं शिवं। पार्वत्युवाच भगवन् देवदेवेश लोकनाथ जगद्गुरो शोकाकुलानां लोकानां केन रक्षा भवेद्ध्रुवं। संग्रामे संकटे घोरे भूतप्रेतादिके भये दुःखदावाग्निसन्तप्त चेतसां दुःखभागिनाम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि लोकानां हितकाम्यया विभीषणाय रामेण प्रेम्णा दत्तं च यत्पुरा। कवचं कपिनाथस्य वायुपुत्रस्य धीमतः गुह्यं ते सम्प्रवक्ष्यामि विशेषात् शृणु सुन्दरी। ॐ अस्य श्रीहनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप्छन्दः श्रीमहावीरो हनुमान् देवता मारुतात्मज इति बीजम्। ॐ अञ्जनासूनुरिति शक्तिः। ॐ ह्रैं ह्रां ह्रौं इति कवचम्। स्वाहा इति कीलकम्। लक्ष्मणप्राणदाता इति बीजम्। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। अथ न्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासूनवे हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुसुतात्मने शिखायै वसट्। ॐ वज्रदेहाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ ब्रह्मास्त्रनिवारणाय अस्त्राय फट्। ॐ रामदूताय विद्महे कपिराजाय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ हुं फट् स्वाहा इति दिग्बन्धः। अथ ध्यानम्। ॐ ध्यायेद्बालदिवाकरधृतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं मौञ्जीययज्ञोपवीतारुणरुचिरशिखाशोभितं कुण्डलाङ्गं भक्तानामिष्टदं तं प्रणतमुनिजनं वेदनादप्रमोदम्। ध्यायेद्देवं विधेवं प्लवगकुलपतिं गोष्पदीभूतवार्धिं वज्राङ्गं पिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्धकर्मकुशलं पारावारपराक्रमं वामहस्ते महावृक्षं दशास्यकरखण्डनम् उद्यद्दक्षिणदोरदण्डं हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिद्विभुजं च कृताञ्जलिं कुण्डलद्वयसंसोऽभिमुखाम्भोजं हरिं भजेत्। उद्यदादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। अपराजितनमस्तेस्तु नमस्ते रामपूजित। प्रस्थानं च करिष्यामि सिद्धिर्भवतु मे सदा। यो वारान्निधिमल्पपल्लवमिवोल्लङ्घ्य प्रतापान्वितो वैदेही घनशोकतापहरणे वैकुण्ठतत्त्वप्रियः। अच्छाद्यर्चितराक्षसेश्वरमहादर्पापहारीरणे सोऽयं वानरपुङ्गवोऽवतु सदा युष्मान् समीरात्मजः। वज्राङ्गं पिङ्गकेशं कनकमयलसत्कुण्डलाक्रान्तगण्डं नानाविद्याधिनाथं करतलविधृतं पूर्णकुम्भं दृढं च भक्ताभीष्टाधिकारं विदधति च सदा सर्वदा सुप्रसन्नं। त्रैलोक्यत्राणकारं सकलभुवनगं रामदूतं नमामि। उद्यल्लाङ्गूलकेशप्रलयजलधरं भीममूर्तिं कपीन्द्रं वन्दे रामाङ्घ्रिपद्मभ्रमरपरिवृतं तत्त्वसारं प्रसन्नं। वज्राङ्गं वज्ररूपं कनकमयलसत्कुण्डलाक्रान्तगण्डं दम्भोलिस्तम्भसारप्रहरणविकटं भूतरक्षोधिनाथं वामे करे वैरिभयं वहन्तं शैलं च दक्षे निजकण्ठलग्नं दधानमासाद्य सुवर्णवर्णं भजे ज्वलत्कुण्डलरामदूतं। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमण्डलं दिव्यगेहकदलीवनान्तरे भावयामि पवमाननन्दनम्। ईश्वर उवाच। इति वदति विशेषाद्राघवो राक्षसेन्द्रं प्रमुदितवरचित्तो रावणस्यानुजोह रघुवरवरदूतं पूजयामास भूयः। स्तुतिभिरकृतार्थः स्वं परं मन्यमानः। वन्दे विद्युद्वलयसुभगस्वर्णयज्ञोपवीतं कर्णद्वन्द्वे कनकरुचिरे कुण्डले धारयन्तम् उच्चैर्हस्यद्युमणिकिरणश्रेणिसम्भाविताङ्गं शत्कौपीनं कपिवरवृतं कामरूपं कपीन्द्रं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं सततं स्मरामि। ॐ नमो भगवते हृदयाय नमः। ॐ आञ्जनेयाय शिरसे स्वाहा। ॐ रुद्रमूर्तये शिखायै वषट्। ॐ रामदूताय कवचाय हुं। ॐ हनुमते नेत्रत्रयाय वौषट्। ॐ अग्निगर्भाय अस्त्राय फट्। ॐ नमो भगवते अङ्गुष्ठाभ्यां नमः। ॐ आञ्जनेयाय तर्जनीभ्यां नमः। ॐ रुद्रमूर्तये मध्यमाभ्यां नमः। ॐ वायुसूनवे अनामिकाभ्यां नमः। ॐ हनुमते कनिष्ठिकाभ्यां नमः। ॐ अग्निगर्भाय करतलकरपृष्ठाभ्यां नमः। अथ मन्त्र उच्यते। ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः। ॐ ह्रीं ह्रौं ॐ नमो भगवते महाबलपराक्रमाय भूतप्रेत पिशाच शाकिनी डाकिनी यक्षिणी पूतना मारी महामारी भैरव यक्ष वेताल राक्षस ग्रह राक्षसादिकं क्षणेन हन हन भञ्जय भञ्जय मारय मारय शिक्षय शिक्षय महामाहेश्वर रुद्रावतार हुं फट् स्वाहा। ॐ नमो भगवते हनुमदाख्याय रुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु ह्रां ह्रीं ह्रूं ठं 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 फट् स्वाहा। ॐ नमो भगवते अञ्जनीगर्भसम्भूताय रामलक्ष्मणानन्दकराय कपिशैन्यप्रकाशनाय पर्वतोत्पाटनाय सुग्रीवसाधकाय रणोच्चाटनाय कुमारब्रह्मचारिणे गम्भीरशब्दोदयाय ॐ ह्रां ह्रीं ह्रूं सर्वदुष्टनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्रहानुभूतभविष्यवर्तमानान् दूरस्थान् समीपस्थान् सर्वकालदुष्टदुर्बुद्धीनुच्चाटयोच्चाटय परबलानि क्षोभय क्षोभय मम सर्वकार्यं साधय साधय हनुमते। ॐ ह्रां ह्रीं ह्रूं फट् देहि। ॐ शिवं सिद्धं ह्रां ह्रीं ह्रूं ह्रौं स्वाहा। ॐ नमो हनुमते परकृतान् तन्त्रमन्त्रपराहङ्कारभूतप्रेत पिशाच परदृष्टि सर्वविघ्न दुर्जन चेटक विधान् सर्वग्रहान् निवारय निवारय वध वध पच पच दल दल किल किल सर्वकुयन्त्राणि दुष्टवाचं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकिनी डाकिनीनां विषं दुष्टानां सर्वविषयान् आकर्षय आकर्षय मर्दय मर्दय भेदय भेदय मृत्यु मृत्पाटयोत्पाटय शोषय शोषय ज्वल ज्वल प्रज्वल प्रज्वल भूतमण्डलं प्रेतमण्डलं पिशाचमण्डलं निराशय निराशय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विषमज्वर माहेश्वरज्वरान् छिन्धि छिन्धि भिन्धि भिन्धि अक्षिशूल वक्षःशूल शरोभ्यन्तरशूल गुल्मशूल पित्तशूल ब्रह्मराक्षसकुल परकुल नागकुल विषं नाशय नाशय निर्विषं कुरु कुरु फट् स्वाहा। ॐ ह्रीं सर्वदुष्टग्रहान् निवारय फट् स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानरमुखाय हन हन पापदृष्टिं षण्ढदृष्टिं हन हन हनुमदाज्ञया स्फुर स्फुर फट् स्वाहा। श्रीराम उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः प्रतीच्यां पातु रक्षोघ्नम् उत्तरस्यामब्धिपारगः उदीच्यामूर्ध्वगः पातु केसरी प्रियनन्दनः अधश्च विष्णुभक्तस्तु पातु मध्ये च पावनिः आवान्तरदिशः पातु सीताशोकविनाशनः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः। भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरम्। नेत्रे छायापहारे च पातु नः प्लगवेश्वरः। कपोलकर्णमूले तु पातु श्रीरामकिङ्करः। नासाग्रे अञ्जनासोनुर्वक्त्रं पातु हरीश्वरः। वाचं रुद्रप्रियः पातु जिह्वां पिङ्गललोचनः। पातु दन्तान् फाल्गुनेष्टश्चिबुकं दैत्यप्राणहृत्। पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः। भुजौ पातु महातेजाः करौ तु चरणायुधः। नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः। वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः। लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरम्। नाभिं च रामदूतस्तु कटिं पात्वनिलात्मजः। गुह्यं पातु महाप्राज्ञः सृक्किणी च शिवप्रियः। ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः। जङ्घे पातु महाबाहुर्गुल्फौ पातु महाबलः। अचलोद्धारकः पातु पादौ भास्करसन्निभः। पादान्ते सर्वसत्त्वाढ्यः पातु पादाङ्गुलिस्तथा। सर्वाङ्गानि महावीरः पातु रोमाणि चात्मवान्। हनुमत्कवचं यस्तु पठेद् विद्वान् विचाक्षणः। स एव पुरुषश्रेष्ठो भक्तिं मुक्तिं च विन्दति। त्रिकालमेककालं वा पठेन्मासत्रयं सदा। सर्वान् रिपून् क्षणे जित्वा स पुमान् श्रियमापुनीयात्। मध्यरात्रे जले स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादितापत्रयनिवारणम्। आर्किवारे स्वत्थमूले स्थित्वा पठति यः पुमान्। अचलां श्रियमाप्नोति सङ्ग्रामे विजयी भवेत्। यः करे धारयेन्नित्यं स पुमान् श्रियमापुनीयात्। विवाहे दिव्यकाले च द्यूते राजकुले रणे। भूतप्रेतमहादुर्गे रणे सागरसम्प्लवे। दशवारं पठेद्रात्रौ मिताहारी जितेन्द्रियः। विजयं लभते लोके मानवेषु नराधिपः। सिंहव्याघ्रभये चाग्नौ सरशस्त्रास्त्रयातने। शृङ्खलाबन्धने चैव कारागृहनियन्त्रणे। कायस्तम्भने वह्निदाहे गात्ररोगे च दारुणे। शोके महारणे चैव ब्रह्मग्रहविनाशने। सर्वदा तु पठेन्नित्यं जयमाप्नोत्यसंशयम्। भूर्जे वा वसने रक्ते क्षौमे वा तालपत्रके। त्रिगन्धेनाथवामस्य लिखित्वा धारयेन्नरः। पञ्चसप्तत्रिलोहैर्वा गोपितं कवचं शुभम्। गले कट्यां बाहुमूले वा कण्ठे शिरसि धारितम्। सर्वान् कामानवाप्नोति सत्यं श्रीरामभाषितम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः। आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। ॐ हनुमानञ्जनाशोनुर्वायुपुत्रो महाबलः। श्रीरामेष्टः फाल्गुनसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनधान्यं भवेत् तस्य दुःखं नैव कदाचन। मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं। वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। श्रीहनुमते नमः। एकदा सुखमासीनं शङ्करं लोकशङ्करं। पप्रच्छ गिरिजाकान्तं कर्पूरधवलं शिवं। पार्वत्युवाच भगवन् देवदेवेश लोकनाथ जगद्गुरो। शोकाकुलानां लोकानां केन रक्षा भवेद्ध्रुवं। संग्रामे संकटे घोरे भूतप्रेतादिके भये। दुःखदावाग्निसन्तप्त चेतसां दुःखभागिनाम्। ईश्वर उवाच शृणु देवि प्रवक्ष्यामि लोकानां हितकाम्यया। विभीषणाय रामेण प्रेम्णा दत्तं च यत्पुरा। कवचं कपिनाथस्य वायुपुत्रस्य धीमतः। गुह्यं ते सम्प्रवक्ष्यामि विशेषात् शृणु सुन्दरी। ॐ अस्य श्रीहनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिः अनुष्टुप् छन्दः श्रीमहावीरो हनुमान् देवता मारुतात्मज इति बीजम्। ॐ अञ्जनासूनुरिति शक्तिः। ॐ ह्रैं ह्रां ह्रौं इति कवचम्। स्वाहा इति कीलकम्। लक्ष्मणप्राणदाता इति बीजम्। मम सकलकार्यसिद्ध्यर्थे जपे विनियोगः। अथ न्यासः। ॐ ह्रां अङ्गुष्ठाभ्यां नमः। ॐ ह्रीं तर्जनीभ्यां नमः। ॐ ह्रूं मध्यमाभ्यां नमः। ॐ ह्रैं अनामिकाभ्यां नमः। ॐ ह्रौं कनिष्ठिकाभ्यां नमः। ॐ ह्रः करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनासूनवे हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुसुतात्मने शिखायै वसट्। ॐ वज्रदेहाय कवचाय हुं। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ ब्रह्मास्त्रनिवारणाय अस्त्राय फट्। ॐ रामदूताय विद्महे कपिराजाय धीमहि तन्नो हनुमान् प्रचोदयात्। ॐ हुं फट् स्वाहा इति दिग्बन्धः। अथ ध्यानम्। ॐ ध्यायेद्बालदिवाकरधृतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखप्रशस्तयशसं देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतम् उद्यन्मार्तण्डकोटिप्रकटरुचियुतं चारुवीरासनस्थं मौञ्जीययज्ञोपवीतारुणरुचिरशिखाशोभितं कुण्डलाङ्गं भक्तानामिष्टदं तं प्रणतमुनिजनं वेदनादप्रमोदं ध्यायेद्देवं विधेवं प्लवगकुलपतिं गोष्पदीभूतवार्धिं वज्राङ्गं पिङ्गकेशाढ्यं स्वर्णकुण्डलमण्डितं नियुद्धकर्मकुशलं पारावारपराक्रमं वामहस्ते महावृक्षं दशास्यकरखण्डनम् उद्यद्दक्षिणदोरदण्डं हनुमन्तं विचिन्तयेत्। स्फटिकाभं स्वर्णकान्तिद्विभुजं च कृताञ्जलिं कुण्डलद्वयसंसोऽभिमुखाम्भोजं हरिं भजेत्। उद्यदादित्यसङ्कासमुदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजम्। अपराजितनमस्तेस्तु नमस्ते रामपूजित। प्रस्थानं च करिष्यामि सिद्धिर्भवतु मे सदा। यो वारान्निधिमल्पपल्लवमिवोल्लङ्घ्य प्रतापान्वितो वैदेही घनशोकतापहरणे वैकुण्ठतत्त्वप्रियः। अच्छाद्यर्चितराक्षसेश्वरमहादर्पापहारीरणे सोऽयं वानरपुङ्गवोऽवतु सदा युष्मान् समीरात्मजः। वज्राङ्गं पिङ्गकेशं कनकमयलसत्कुण्डलाक्रान्तगण्डं नानाविद्याधिनाथं करतलविधृतं पूर्णकुम्भं दृढं च भक्ताभीष्टाधिकारं विदधति च सदा सर्वदा सुप्रसन्नं। त्रैलोक्यत्राणकारं सकलभुवनगं रामदूतं नमामि। उद्यल्लाङ्गूलकेशप्रलयजलधरं भीममूर्तिं कपीन्द्रं वन्दे रामाङ्घ्रिपद्मभ्रमरपरिवृतं तत्त्वसारं प्रसन्नं। वज्राङ्गं वज्ररूपं कनकमयलसत्कुण्डलाक्रान्तगण्डं दम्भोलिस्तम्भसारप्रहरणविकटं भूतरक्षोधिनाथं वामे करे वैरिभयं वहन्तं शैलं च दक्षे निजकण्ठलग्नं दधानमासाद्य सुवर्णवर्णं भजे ज्वलत्कुण्डलरामदूतं। पद्मरागमणिकुण्डलत्विषा पाटलीकृतकपोलमण्डलं दिव्यगेहकदलीवनान्तरे भावयामि पवमाननन्दनम्। ईश्वर उवाच। इति वदति विशेषाद्राघवो राक्षसेन्द्रं प्रमुदितवरचित्तो रावणस्यानुजोह रघुवरवरदूतं पूजयामास भूयः। स्तुतिभिरकृतार्थः स्वं परं मन्यमानः। वन्दे विद्युद्वलयसुभगस्वर्णयज्ञोपवीतं कर्णद्वन्द्वे कनकरुचिरे कुण्डले धारयन्तम् उच्चैर्हस्यद्युमणिकिरणश्रेणिसम्भाविताङ्गं शत्कौपीनं कपिवरवृतं कामरूपं कपीन्द्रं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं सततं स्मरामि। ॐ नमो भगवते हृदयाय नमः। ॐ आञ्जनेयाय शिरसे स्वाहा। ॐ रुद्रमूर्तये शिखायै वषट्। ॐ रामदूताय कवचाय हुं। ॐ हनुमते नेत्रत्रयाय वौषट्। ॐ अग्निगर्भाय अस्त्राय फट्। ॐ नमो भगवते अङ्गुष्ठाभ्यां नमः। ॐ आञ्जनेयाय तर्जनीभ्यां नमः। ॐ रुद्रमूर्तये मध्यमाभ्यां नमः। ॐ वायुसूनवे अनामिकाभ्यां नमः। ॐ हनुमते कनिष्ठिकाभ्यां नमः। ॐ अग्निगर्भाय करतलकरपृष्ठाभ्यां नमः। अथ मन्त्र उच्यते। ॐ ऐं ह्रीं श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रौं ह्रः। ॐ ह्रीं ह्रौं ॐ नमो भगवते महाबलपराक्रमाय भूतप्रेत पिशाच शाकिनी डाकिनी यक्षिणी पूतना मारी महामारी भैरव यक्ष वेताल राक्षस ग्रह राक्षसादिकं क्षणेन हन हन भञ्जय भञ्जय मारय मारय शिक्षय शिक्षय महामाहेश्वर रुद्रावतार हुं फट् स्वाहा। ॐ नमो भगवते हनुमदाख्याय रुद्राय सर्वदुष्टजनमुखस्तम्भनं कुरु कुरु ह्रां ह्रीं ह्रूं ठं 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 फट् स्वाहा। ॐ नमो भगवते अञ्जनीगर्भसम्भूताय रामलक्ष्मणानन्दकराय कपिसैन्यप्रकाशनाय पर्वतोत्पाटनाय सुग्रीवसाधकाय रणोच्चाटनाय कुमारब्रह्मचारिणे गम्भीरशब्दोदयाय ॐ ह्रां ह्रीं ह्रूं सर्वदुष्टनिवारणाय स्वाहा। ॐ नमो हनुमते सर्वग्रहानुभूतभविष्यवर्तमानान् दूरस्थान् समीपस्थान् सर्वकालदुष्टदुर्बुद्धीनुच्चाटयोच्चाटय परबलानि क्षोभय क्षोभय मम सर्वकार्यं साधय साधय हनुमते। ॐ ह्रां ह्रीं ह्रूं फट् देहि। ॐ शिवं सिद्धं ह्रां ह्रीं ह्रूं ह्रौं स्वाहा। ॐ नमो हनुमते परकृतान् तन्त्रमन्त्रपराहङ्कारभूतप्रेतपिशाच परदृष्टि सर्वविघ्न दुर्जन चेटकविधान् सर्वग्रहान् निवारय निवारय वध वध पच पच दल दल किल किल सर्वकुयन्त्राणि दुष्टवाचं फट् स्वाहा। ॐ नमो हनुमते पाहि पाहि एहि एहि सर्वग्रहभूतानां शाकनी डाकनीनां विषं दुष्टानां सर्वविषयान् आकर्षय आकर्षय मर्दय मर्दय भेदय भेदय मृत्यु मृत्पाटयोत्पाटय शोषय शोषय ज्वल ज्वल प्रज्वल प्रज्वल भूतमण्डलं प्रेतमण्डलं पिशाचमण्डलं निराशय निराशय भूतज्वर प्रेतज्वर चातुर्थिकज्वर विषमज्वर माहेश्वरज्वरान् छिन्धि छिन्धि भिन्धि भिन्धि अक्षिशूल वक्षःशूल सरोभ्यन्तरशूल गुल्मशूल पित्तशूल ब्रह्मराक्षसकुल परकुल नागकुल विषं नाशय नाशय निर्विषं कुरु कुरु फट् स्वाहा। ॐ ह्रीं सर्वदुष्टग्रहान् निवारय फट् स्वाहा। ॐ नमो हनुमते पवनपुत्राय वैश्वानरमुखाय हन हन पापदृष्टिं षण्ढदृष्टिं हन हन हनुमदाज्ञया स्फुर स्फुर फट् स्वाहा। श्रीराम उवाच। हनुमान् पूर्वतः पातु दक्षिणे पवनात्मजः प्रतीच्यां पातु रक्षोघ्नम् उत्तरस्यामब्धिपारगः उदीच्यामूर्ध्वगः पातु केसरी प्रियनन्दनः अधश्च विष्णुभक्तस्तु पातु मध्ये च पावनिः आवान्तरदिशः पातु सीताशोकविनाशनः लङ्काविदाहकः पातु सर्वापद्भ्यो निरन्तरं सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः बालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरं नेत्रे छायापहारी च पातु नः प्लगवेश्वरः कपोलकर्णमूले तु पातु श्रीरामकिङ्करः नासाग्रे अञ्जनासोनुर्वक्त्रं पातु हरीश्वरः वाचं रुद्रप्रियः पातु जिह्वां पिङ्गललोचनः पातु दन्तान् फाल्गुनेष्टश्चिबुकं दैत्यप्राणहृत् पातु कण्ठं च दैत्यारिः स्कन्धौ पातु सुरार्चितः भुजौ पातु महातेजाः करौ तु चरणायुधः नखान्नखायुधः पातु कुक्षिं पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्काविभञ्जनः पातु पृष्ठदेशे निरन्तरं नाभिं च रामदूतस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञः सृक्किणी च शिवप्रियः ऊरू च जानुनी पातु लङ्काप्रसादभञ्जनः जङ्घे पातु महाबाहुर्गुल्फौ पातु महाबलः। अचलोद्धारकः पातु पादौ भास्करसन्निभः। पादान्ते सर्वसत्त्वाढ्यः पातु पादाङ्गुलिस्तथा। सर्वाङ्गानि महावीरः पातु रोमाणि चात्मवान्। हनुमत्कवचं यस्तु पठेद् विद्वान् विचाक्षणः। स एव पुरुषश्रेष्ठो भक्तिं मुक्तिं च विन्दति। त्रिकालमेककालं वा पठेन्मासत्रयं सदा। सर्वान् रिपून् क्षणे जित्वा स पुमान् श्रियमापुनीयात्। मध्यरात्रे जले स्थित्वा सप्तवारं पठेद्यदि। क्षयापस्मारकुष्ठादितापत्रयनिवारणम्। आर्किवारे स्वत्थमूले स्थित्वा पठति यः पुमान्। अचलां श्रियमाप्नोति सङ्ग्रामे विजयी भवेत्। यः करे धारयेन्नित्यं स पुमान् श्रियमापुनीयात्। विवाहे दिव्यकाले च द्यूते राजकुले रणे। भूतप्रेतमहादुर्गे रणे सागरसम्प्लवे। दशवारं पठेद्रात्रौ मिताहारी जितेन्द्रियः। विजयं लभते लोके मानवेषु नराधिपः। सिंहव्याघ्रभये चाग्नौ सरशस्त्रास्त्रयातने। शृङ्खलाबन्धने चैव कारागृहनियन्त्रणे। कायस्तम्भने वह्निदाहे गात्ररोगे च दारुणे। शोके महारणे चैव ब्रह्मग्रहविनाशने। सर्वदा तु पठेन्नित्यं जयमाप्नोत्यसंशयम्। भूर्जे वा वसने रक्ते क्षौमे वा तालपत्रके। त्रिगन्धेनाथवामस्य लिखित्वा धारयेन्नरः। पञ्चसप्तत्रिलोहैर्वा गोपितं कवचं शुभम्। गले कट्यां बाहुमूले वा कण्ठे शिरसि धारितम्। सर्वान् कामानवाप्नोति सत्यं श्रीरामभाषितम्। उल्लङ्घ्य सिन्धोः सलिलं सलीलं यः शोकवह्निं जनकात्मजायाः। आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम्। ॐ हनुमानञ्जनाशोनुर्वायुपुत्रो महाबलः। श्रीरामेष्टः फाल्गुनसखः पिङ्गाक्षोमितविक्रमः। उदधिक्रमणश्चैव सीताशोकविनाशनः। लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः। द्वादशैतानि नामानि कपीन्द्रस्य महात्मनः। स्वापकाले प्रबोधे च यात्राकाले च यः पठेत्। तस्य सर्वभयं नास्ति रणे च विजयी भवेत्। धनधान्यं भवेत् तस्य दुःखं नैव कदाचन। ॐ ब्रह्माण्डपुराणान्तर्गते नारद अगस्त्य संवादे श्रीरामचन्द्रकथित पंचमुखे एकमुखी हनुमत्कवचं संपूर्णम्। प्रिय दर्शकों, भगवान श्री राम जी के द्वारा कहा गया यह हनुमान जी का कवच बहुत ही प्रभावशाली है। इसका पाठ श्रवण करने से आपके संपूर्ण मनोरथ सिद्ध होंगे। आप पाठ अवश्य करें अथवा श्रवण करें। यदि हमारे चैनल में नए हैं तो चैनल को सब्सक्राइब करें एवं बेल आइकन के बटन को दबाएं ताकि आगामी वीडियो की सूचना आपको मिल सके। मिलते हैं अगले वीडियो में। जय श्री राम।